द्वादश स्कन्धः अथ षष्ठोऽध्यायः फ्रॉम श्लोका 69 68 यदुहवव विबुदर्शभ सवितरदः तपत्यनुसवनम् अहरहः आम्नाय विधिना अखिल दुरित वृजिन बीजावभर्जन भगवतः समविधीमहि तपन मंडलम् अखिल दुरित वृजिन बीजावभर्जन भगवतः समविधीमहि तपन मंडलम् अखिल दुरित वृजिन बीजावभर्जन भगवतः समविधीमहि तपन मंडलम् विबुधर्षभसवितरदः तपत्यनुसवनमहरः आम्नाय विधिना उपतिष्ठमानानाम् अखिल दुरित वृजिन बीजावभर्जन भगवतः समधिमहि तपन मंडलम् विबुधर्षभसवितरदः तपत्यनुसवनमहरः आम्नाय विधिना उपतिष्ठमानानाम् अखिल दुरित वृजिन बीजावभर्जन भगवतः समधिमहि तपन मंडलम् य इह भावस्थिरचरनिकराणां निजनिकेतनानामल इन्द्रियासु गणान् अनात्मनः स्वयं आत्मान्तर्यामि प्रचोदयति य इह भावस्थिरचरनिकराणां निजनिकेतनानामल इन्द्रियासु गणान् अनात्मनः स्वयमात्मान्तर्यामि प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रहगिलितम् मृतकमिव विवेचतनं विचेतनम् अवलोक्य
अनुकम्पया अनुकम्पया परमकारुणिक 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 ईक्षयैव उत्थाप्य ईक्षयैव उत्थाप्य ईक्षयैव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्य हर हर सवनं श्रेयसी स्वधर्माख्य हर हर सवनं श्रेयसी स्वधर्माख्य आत्मावस्थानेन प्रवर्तयत्यवनिपतिरिव साधूनां भयम् उदीरयन् अटति आत्मावस्थाने प्रवर्तयत्यवनिपतिरिव साधूनां भयमुदीरयन् अटति आत्मावस्थाने प्रवर्तयत्यवनिपतिरिव साधूनां भयमुदीरयन् अटति य एवेमं लोकम् अतिकराल वदनान्धकार संख्या अजगर ग्रहगिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिक ईक्षयैव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्य आत्मावस्थाने प्रवर्तयत्यवनिपतिरिव साधूनां भयमुदीरयन् अटति य एवेमं लोकम् अतिकराल वदनान्धकार संज्ञानजगरग्रहनिमितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिक ईक्षयैवोत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्य आत्मावस्थाने प्रवर्तयत्यवनिपतिरिव साधूनां भयमुदीरयन् अटति एवं लोकम् अतिकराल वदनान्धकार संज्ञानजगरग्रहनिमितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिक ईक्षयैवोत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्य आत्मावस्थाने प्रवर्तयत्यवनिपतिरिव साधूनां भयमुदीरयन् अटति परित आशापालैः तत्र तत्र कमलकोशाञ्जलिभिरुपहृतार्हणः परितः तत्र कमलकोशाञ्जलिभिरुपहृतार्हणः परितः आशापालैः तत्र कमलकोशाञ्जलिभिरुपहृतार्हणः अतः भगवन्तव चरणनलिनयुगल त्रिभुवना गुरुभिः वन्दितमहमहम् अथः भगवन्तव चरणनलिनयुगलं त्रिभुवनगुरुभिर्वन्दितमहम् अथः भगवन्तव चरणनलिनयुगलं त्रिभुवनगुरुभिर्वन्दितमहम् अयातयाम यादयाम यजुक्काम उपसरामीति यजुक्काम उपसरामीति अतः भगवन्तव चरणनलिनयुगलं त्रिभुवन गुरुभिः वन्दितमहम् अयातयाम यजुक्काम उपसरामीति सूत उवाच
एवं स्तुतः स भगवान् वाजिरूपधरो हरिः एवं स्तुतस्य भगवान् वाजिरूपधरो हरिः एवं स्तुतस्य भगवान् वाजिरूपधरो हरिः यजूंषि अयातयामानि मुनयेदात् प्रसादितः यजोंषि मुनयेदात् प्रसादितः यजोंषि अयातयामानि मुनयेदात् प्रसादितः सूतोवाच एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजोंषि अयातयामानि मुनयेदात् प्रसादितः यजुर्भिरकरोच्छाकादश पञ्चशतैर्विभुः जगृहुर्वाजसंन्यस्ताः काण्वमाद्यन्दिनादयः जैमिने सामगस्यासीत् सुबन्तुः तनयो मुनिः जैमिने सामगस्यासीत् सुबन्तुः तनयो मुनिः जैमिने सामगस्यासीत् सुबन्तुः तनयो मुनिः तुन्वान्तु तत्सुतस्या सुकर्मा चापि तच्छिच्यः सामवेदतरोर्महान् कर्मा चापि तच्छिष्यः सामवेदतरोर्महान् सुकर्मा चापि तच्छिष्यः सामवेदतरोर्महान् सहस्रसंहिता भेदं चक्रे साम्नां ततो द्विजः सुकर्मा चापि तच्छिष्यः सामवेदतरोर्महान् सहस्रसंहिता भेदं चक्रे साम्नां ततो द्विजः हिरण्यनाभः कौसल्यः पौष्यञ्जिश्च सुकर्मणः शिष्यो जगृहतुश्चान्य आवन्त्यो ब्रह्मवित्तमः शिष्यो जगृहतुश्चान्यो ब्रह्मवित्तमः हिरण्यनाभः कौसल्यः पौष्यजिश्च सुकर्मणः शिष्यो जगृहतुश्चान्यो ब्रह्मवित्तमः उदीच्या समगा शिष्या आसन् पञ्चशतानि वै
औष्यञ्चावन्त्ययोश्चापि तांश्च प्राच्यान् प्रचक्षते ओष्यञ्चावन्त्ययोश्चापि तांश्च प्राच्यान् प्रचक्षते उदीच्य सामगा शिष्या आसन् पञ्चशतानि ओष्यञ्चावन्त्ययोश्चापि तांश्च प्राच्यान् प्रचक्षते लौगाक्षिर्माङ्गलिकुल्यः कुसीदकुक्षिरेव च पौष्यञ्जिशिष्या जगृहुः संहितास्ते शतं शतम् लोकाक्षर्माङ्गलिकुल्यः कुसीदकुक्षिरेव च ओष्यन्ति शिष्या जगृहुः संहितास्ते शतं शतम् कृतो हिरण्यनाभस्य 24 संहिताः हिरण्यनाभस्य 24 संहिताः कृतो हिरण्यनाभस्य 24 संहिताः शिष्य ऊचे स्वशिष्येभ्यः शेषा आवन्त्य आत्मवान् स्वशिष्येभ्यः शेषा आवन्त्य आत्मवान् शिष्योचे स्वशिष्येभ्यः शेषा आवन्त्य आत्मवान् कृतो हिरण्यनाभस्य 24 संहिताः शिष्योचे स्वशिष्येभ्यः शेषा आवन्त्य आत्मवान् श्री हरये नमः श्रीमद्भागवते